श्रीगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। यो नित्यमच्युतपदाम्बुजयुग्मरुक्म व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतः अस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। विशिष्टाद्वैतवेदान्तदृष्ट्या ईश्वरनिरूपणम् इति विषयमादाय किञ्चित् प्रतिपादयितुम् इहे। अयम् ईश्वरः सर्वेश्वरत्वं, सर्वशेषित्वं, सर्वकर्मसमाराध्यत्वं, सर्वफलप्रदत्वं, सर्वाधारत्वं, सर्वकार्योत्पादकत्वं, स्वज्ञानस्वेतरसमस्तद्रव्यशरीरत्वम् इत्यादीनि ईश्वरलक्षणानि। अयम् ईश्वरः सूक्ष्मचिदचिद्विशिष्टवेशेन जगत् उपादानकारणं भवति। संकल्पविशिष्टवेशेन निमित्तकारणं भवति। कालादि अंतर्यामी वेशेन सहकारीकारणं भवति। कार्यरूपेण विकारयोग्यं वस्तु उपादानकारणं। कार्यतया परिणामयित्री निमित्तं। कार्य उत्पत्त्युपकरणं वस्तु सहकारी कारणं। यद्वा उत्तरावस्था विशिष्ट स्वरूपापेक्षया तदनुगुण नियत पूर्वभावावस्था विशिष्टम उपादानम। यथा घटत्वावस्था विशिष्ट मृद्द्रव्यापेक्षया पिंडत्वावस्था विशिष्ट तदेव द्रव्यम। परिणाम उन्मुख्यातिरिक्तेन अकारेण अपेक्षितं कारणं निमित्तम्। अस्मिन् पक्षे सहकारी कारणस्य निमित्ते एव अंतर्भावः। एवं त्रिविध कारणपक्षे कारणद्वयपक्षे च कारणलक्षणलक्षितत्वात् जगत्कारणत्वं भगवतः नारायणस्यैव सम्भवति। तर्हि इदानीम् ईश्वरलक्षणानि पश्यामः। सर्वनियन्त्रित्वमिति ईश्वरस्य लक्षणम्। ईश्वरः सकलपदार्थानां नियन्ता, अतः सर्वनियन्त्रित्वम् ईश्वरस्य लक्षणम्। सर्वशब्देन ईश्वर व्यतिरिक्तः सर्वः चेतनः अचेतनविशिष्ट पदार्थ समूह स्वीकार्यः भवति। ईश्वरः सर्वानपि स्वस्य अपेक्षया इतर पदार्थान् अंतर्यामी रूपेण नियमयति। अतः स्वेतरा समस्त वस्तु नियन्त्रित्वम् इति ईश्वरस्य लक्षणं पर्यवसति। ईश्वरस्य इतर लक्षणानि कानि पश्यामः। एवं ईश्वरस्य सर्वेश्वरत्वं, सर्वशेषित्वं, सर्वकर्मसमाराध्यत्वं, सर्वफलप्रदत्वं, सर्वाधारत्वं, सर्वकार्योत्पादकत्वम् इत्यादीनि अपि लक्षणानि सन्ति। तर्हि सर्वेश्वरत्वं नाम किम्? सर्वपदार्थं प्रति अयमीश्वरः नियन्ता, अतः अयमीश्वरः सर्वेश्वरः इति कथ्यते। अनन्तरं सर्वशेषित्वं। सर्वशेषित्वम् इति भगवतः अपरं लक्षणं। शेषः अस्य अस्ति इति शेषी। शेषत्वं नाम यथेष्ट विनियोगार्हत्वं। पुरुषः स्वेच्छया यं पदार्थम् उपभोक्तुं शक्नोति सः पदार्थः शेषः। तादृशः शेषविशिष्टः भवति शेषी। एवं एतादृश सर्वशेषपदार्थानां कृते ईश्वरः शेषी, अतः सर्वशेषित्वम् इति ईश्वरस्य लक्षणं भवति। अनन्तरं सर्वकर्मसमाराध्यः। एवं सकलकर्मभिः अयम् ईश्वरः पूजनीयः, अतः ईश्वरस्य सर्वकर्मसमाराध्यः इति नाम आगतम्। सर्वकर्मफलप्रदः। अयं भगवान् सकलकर्मणां फलं ददाति, अतः सर्वकर्मफलप्रदः इति नाम आगतम्। सर्वाधारः इत्यपि। एवं सकलपदार्थानां पदार्थं प्रति अयं भगवान् आश्रयः, अतः अयं सर्वाधारः इति नाम। सर्वकार्योत्पादकश्च ईश्वरः। सर्वेषां कार्याणामपि उत्पादकः सः एव, अतः सर्वकार्योत्पादकः ईश्वरस्य एव। तर्हि इदानीं लक्षणम् ईश्वरस्य लक्षणं, तर्हि कस्यापि लक्षणं ज्ञातव्यमस्ति आदौ चेत्
लक्षणं नाम किमस्ति ज्ञातव्यमस्ति। लक्षणं नाम सजातीय विजातीय व्यवर्तकः लक्ष्यगतः कश्चित् लोकप्रसिद्धः धर्मः। तर्हि सर्वकार्याणाम् उत्पादयितृत्वात् भगवान् सर्वकार्योत्पादकः इति उक्तम्। अतिव्याप्तदोषत्रयरहितः धर्मः वा लक्षणं। तर्हि यस्य लक्षणं तत् लक्ष्यं। तर्हि शासनादिमत्यं लक्षणमस्ति। कस्याः लक्षणं? गोः। तर्हि गोः लक्ष्या, शासनादिमत्यं तु तस्य लक्षणमिति। ईश्वरस्य स्वरूपलक्षणम् इति पश्यामः। व्यापकत्वे सति चेतनत्वं सर्वेश्वरत्वम् इत्यादिकम् ईश्वरस्य स्वरूपलक्षणं। सकलचेतन अचेतनविशिष्टस्य ब्रह्मणः सर्वजगत्सृष्टुत्वं सर्वजगत्प्रलयाधारत्वम् इत्यादिकं तस्य स्वरूपलक्षणं भवति। विशिष्टस्य ब्रह्मणः लक्षणं जगत्कारणत्वम्। अनन्तरं ब्रह्मस्वरूपस्य लक्षणं सर्वचेतन अचेतननियन्त्रित्वमिति। सर्वे शब्दाः भगवद्वाचकाः इति अस्मिन् सिद्धान्ते उच्यन्ते। तर्हि विशिष्टाद्वैतसिद्धान्ते सर्वेषां शब्दानां भगवान् एव मुख्यः अर्थः। यथा गोशब्दः गोत्वजातिवाचकः, तद्वारा गोशरीरवाचकः। गोशरीरप्रतिपादनद्वारा तत्र वर्तमानं चेतनम् अभिधत्ते, तथा तस्य चेतनस्यापि आत्मभूतं परमात्मनमपि गोशब्दः अभिधत्ते इति सिद्धान्तः। इयं वृत्तिः एव अपर्यवसानवृत्तिः इति कथ्यते। तर्हि किमस्ति? यथा अन्यानि ज्ञानानि तथा वाक्येन जन्यं ज्ञानमपि सर्वशेषविषयकत्वं भवति। विशेषः नाम भेदः। तथा च सर्वाणि वाक्यानि भेदविषयकज्ञानमेव जनयन्ति इति सिद्धान्तः। एवं सर्वे शब्दाः भगवद्वाचकाः इति विशिष्टाद्वैत वेदान्तस्य सिद्धान्तः। तर्हि पूर्वे आगतम् अपर्यवसानवृत्तिः। का नाम अपर्यवसानवृत्तिः? किं नाम अपर्यवसानमिति चेत् यः अर्थः प्रथमतः गबादिशब्दात् प्रतीयते तन्मात्रे पर्यवसितत्वाभावः। तस्मात् गबादिशब्दः अपि भगवद्वाचकाः। केचित् शब्दाः साक्षात् भगवद्वाचकाः, यथा विष्णुनारायणादिशब्दाः। गबादिशब्दाः गबादिरूपचेतनप्रतिपादनद्वारा भगवद्वाचकाः। अत्र प्रमाणम् अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इति श्रुतिः एव। इयं श्रुतिः भगवान् सर्वेषु वस्तुषु अनुप्रविश्य तत्तत् आकारं तत्तत् नाम वाच्यत्वं च भजति इति प्रतिपादयति। तर्हि शब्दाः द्विविधाः अत्र। साक्षात् भगवद्वाचकाः शब्दाः, परम्परया भगवद्वाचकाः। साक्षात् भगवद्वाचकाः यथा विष्णुनारायणादिशब्दाः, परम्परया भगवद्वाचकाः यथा गबादिशब्दाः। गबादिरूपचेतनप्रतिपादनद्वारा भगवद्वाचकाः एते गबादिशब्दाः। तर्हि भगवता ब्रह्मणा पदार्थेषु त्रिविधकरणं क्रियते। त्रिविधकृतेषु पदार्थेषु स्वयं अन्तः प्रविश्य नामरूपव्याकरणं विधाय भगवान् तत्तत् शब्दवाच्यः तत्तदाकारविशिष्टः भवति। अयं विचारः छान्दोग्योपनिषत् प्रभृतिषु प्रसिद्धः वर्तते। अतः भगवान् सर्वेषु चेतनेषु अचेतनेषु च अन्तर्यामी भवति इति सः भगवान् सर्वस्य शब्दस्य अर्थः। गोः गच्छति इत्यादौ गोत्रस्य बोधकः। गोशब्दः गोरूपाकृतिविशिष्टं शरीरं, शरीरविशिष्टम् आत्मानं च कथयति इति वयम् अवगच्छामः। अत्र अयम् आशयः दण्डशब्दः ससंयुक्तं पुरुषं न बोधयति। गोशब्दस्तु गोत्वसम्बन्धी शरीरमेव बोधयति। अतः अत्र विशेषः कः इति चेत् दण्डस्य तदाश्रयस्य च पुरुषस्य संयोगसम्बन्धः, परन्तु गोत्वस्य तदाश्रयस्य च अपृथक् सिद्धसम्बन्धः। अत्र शब्दः दण्डः इति शब्दः अस्ति। दण्डशब्देन कः अर्थः बोध्यः इति चेत् ससंयुक्तं पुरुषं न बोधयति। दण्डस्य तदाश्रयस्य पुरुषस्य संयोगरूपेण सम्बन्धः तत्र विद्यते। परन्तु गौः इति शब्दश्रवणे सति
तत्र बोध्यार्थः जायते गोत्वसम्बन्धी गोशरीरमेव तत्र बोधयति। गोत्वस्य तदाश्रयस्य अपृथक् सिद्धिः तत्र अपृथक् रूपेण अस्ति तत्र। अतः तत्र वदति इदानीं किमस्ति, सर्वे शब्दाः भगवन्तं बोधयन्ति। शरीरी भावः अपृथक् सिद्धि सम्बन्धश्च इति तद्विषये किञ्चित् पश्यामः। तर्हि विशिष्टाद्वैतसिद्धान्ते मुख्यः प्रमेयः जगतः च ब्रह्मणः शरीरी भावः। ब्रह्म आत्मा जगत् तस्य भगवतः शरीरं। यथा अस्माकम् आत्मनः इदं भौतिकं शरीरं भवति, तद्वत् भगवतः सर्वेऽपि चेतनाः सर्वेऽपि अचेतनाः च शरीरभूताः भवन्ति। अपृथक् सिद्धसम्बन्धस्तु नियामकः अस्ति गोशब्दस्य गोत्ववाचकस्य गोशरीरबोधने। एवमेव गोशरीरस्य तदाश्रयस्य तदात्मनश्च अपृथक् सिद्धिः वर्तते। तदात्मनः भगवतश्च अपृथक् सिद्धिः वर्तते इति गोशब्दवाचकः भगवत्पर्यन्तः इति सिद्धान्तः। तर्हि लोके गवादिशब्दाः भगवती न प्रयुज्यन्ते। कुतः इति चेत् व्युत्पत्तिः पूर्णा चेत् एते शब्दाः भगवती प्रयुज्यन्ते एव। वेदान्तश्रवणेन व्युत्पत्तिः पूर्यते इति हि भगवता भाष्यकारेण वेदार्थसंग्रहे उक्तं। व्युत्पत्तिः यदि न पूर्णा तदानीम् एकदेशे शब्दानां प्रयोगः भवति। सर्ववचसां प्रतिष्ठा यत्र शाश्वती इति स्मृतिवाक्यमपि सर्वेषां शब्दानां भगवती एव प्रतिष्ठा इति वदति। इमां वृत्तिम् अपर्यवसानां वृत्तिं ब्रुवन्ति आचार्याः। एते शब्दाः चेतनाचेतनेषु अपर्यवस्यन्तः भगवती एव पर्यवसन्ति इति अर्थः। अस्य इत्युक्ते अस्य प्रतिपादनस्य कः सारः इत्युक्ते मया यदुक्तं तत्र सारः यदस्ति यः अस्ति, ईश्वरः सकलपदार्थानां नियन्ता इत्यतः सर्वनियन्त्रित्वम् ईश्वरस्य लक्षणमिति। अनन्तरम् ईश्वरस्य सर्वेश्वरत्वं, सर्वशेषित्वं, सर्वकर्मसमाराध्यत्वं, सर्वफलप्रदत्वं, सर्वाधारत्वं, सर्वकार्योत्पादकत्वम् इत्यादीनि लक्षणानि सन्ति। सर्वपदार्थं प्रति अयम् ईश्वरः स्वामी, अतः अयम् ईश्वरः सर्वेश्वरः इति कथ्यते। सर्वस्य जगतः यथेष्ट विनियोगार्हत्वात् सर्वशेषित्वम् ईश्वरस्य लक्षणमिति। सकलकर्मभिः पूजनीयत्वात् ईश्वरः सर्वकर्मसमाराध्यः इति। सकलपदार्थं प्रति आश्रयत्वात् सर्वाधारः। सर्वकार्याणाम् उत्पादयित्रित्वात् भगवान् सर्वकार्योत्पादकः। एवमेव उक्त्वा अहम् अत्रैव मद्वचनं विरमामि।